गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तै येन चराचरा तत्पदं दर्शित येन तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः स्थावरञ्जङ्गमं व्याप्तं येन कृत्स्नं चराचरां तत्पदं दर्शित येन तस्मै श्रीगुरवे नमः चिद्रूपेण परिव्याप्तं त्रैलोक्यं स तत्पदं दर्शितै येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्ना समुद्भासितमूर्तये वेदान्ताम्बुजसूर्याय तस्मै श्रीगुरवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जना बिन्दुनादकलातीत तस्मै श्रीगुरवे नमः ज्ञहनशक्तिसमारूढास्तत्त्वमाला विभूषितः मुक्ति मुक्ति प्रदाता तस्म श्रीगुरव न नमः अनेकजन्म संप्त कर्में धन विदाने आत्मज्ञानाग्निदानेन तस्मै श्रीगुरवे नमः शोषणं भवसिन्धोश्च प्रापणं सारसम्पदः यस्य पादोदकम् सम्यक् तस्मै श्रीगुरवे नमः न गुरोरधिगं तत्त्वं न गुरोरधिगन्तपः तत्त्वज्ञानपरं नास्ति तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरो श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः गुरुरादिरनादिश्च गुरोः परमदैवतां गुरोः परतरन्नास्ति तस्मै श्रीगुरवे नमः ब्रह्मानन्दां परमसुखदां केवलं ज्ञानमूर्तिं द्वन्द्वातीतां गगनसदृशां तत्त्वमस्यादिलक्ष्याम् एकां नित्यां विमलमचलां सर्वधी साक्षिभूतां भावातीतां त्रिगुणरहितां सद्गुरं तन्नमामि अवधूतचिन्तनश्रीगुरुदेवदत्ता